आदित्यहृदयम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्या द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्योर्भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वविवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशः तेजस्वीरश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदःकालो यमः सोमह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगः पूषाघभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदश्वः सहर्षार्चित् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः स्वस्थावस्थामार्थाण्डांशुमान् हिरण्यगर्भशिशिरस्थपनो भास्करो रविः अग्निगर्भोदिते पुत्र संख्यशिशिरनाशनः व्योमनाथस्थमो भेदि रज्जुस्सामपारगः घनावृष्टिरपां मित्रो विन्द्यवीथिफलङ्गमः आतापि मण्डली मृत्युपिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वद्भवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्रायणे नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्थाण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्य आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञायाग्नितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वन्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वै भूतं तदेव सृजति प्रभुः आयत्तेष तपत्तेष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्तिभूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतोनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्मै न मेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्
एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवं राघव प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्वा तु परं हर्षमवाप्तवान् तिरार्चम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष हृष्ठात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य द्रतोऽभवत् अथर्ववधं निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमानः निशिचर पतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्वरेति।